द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरितश्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरितश्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरितश्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरितश्वश्च अष्टमं च विभावसुः नवमं दिनकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयोमूर्तिः द्वादशं सूर्य एव च। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तम् चतुर्थं तु प्रभाकरः पञ्चमं तु सहस्रांशुः षष्ठं त्रैलोक्यलोचनः सप्तमं हरितश्वश्च अष्टमं च विभावसुः नवमं दिन
श्रुतिकरं प्रोक्तो दशमं द्वादशात्मकः एकादशं त्रयो मूर्तिः द्वादशं सूर्य एव च।